ओम शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुर्क्रमः। नमो ब्रह्मणे नमस्ते वायु त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ओम शांति शांति शांतिः। ओम नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदाय कर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्तो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। द्वाविंशतितमश्लोकतः उच्चारणं कुर्मः। उपेक्ष्य नामरूपे द्वे चिदानन्दतत्परः समाधिं सर्वदा कुर्यात् हृदये वाथवा बहिः सविकल्पो निर्विकल्पः समाधिर्द्विविधो हृदि दृश्य शब्दानुभेदेन सविकल्पः पुनर्द्विधा कामाद्याश्चित्तगा दृश्याः तत्साक्षित्वेन चेतनम् ध्यायेत् दृश्यानुविद्धोऽयम् समाधिः सविकल्पकः असङ्गः सच्चिदानन्दः स्वप्रभो द्वैतवर्जितः अस्मीति शब्दविद्धोऽयम् समाधिः
सविकल्पकः समाधिर्विकल्पकः स्वानुभूतिरसावेशात् स्वानुभूतिरसावेशात् दृश्यशब्दावुपेक्ष्यतु दृश्यशब्दावुपेक्षितु निर्विकल्पः समाधिः स्यात् निर्विकल्पः समाधिस्स्यात् निवातस्थितदीपवत् निवातस्थितदीपवत् हृदीव बाह्यदेशे हृदीबाह्यदेशे यस्मिन् कस्मिंश्च वस्तुनि यस्मिन् कस्मिंश्च वस्तुनि समाधिराद्य सन्मात्रा समाधिराद्यसन्मात्रा नामरूप पृथक्कृतिः नामरूपपृथक्कृतिः यथा हृद्देशे तथैव बहिरपि समाधिः इति। हृद्देशे त्रिधा समाधिः सूचितः, बहिर्देशे बाह्यदेशे अपि त्रिधा समाधिः सूच्यते। त्रिधा समाधिः इत्युक्ते पूर्ववर्गे अस्माभिः चर्चितमासीत्। स्वाभाविकतया समाधिः इति यदा उच्यते तदा सविकल्पकः समाधिः उत निर्विकल्पकः समाधिः। निर्विकल्पकः समाधिः इति समाधेः पूर्णावस्था अस्ति, सविकल्पकः समाधिरपि समाधेः पूर्णावस्था अस्ति, परन्तु तत्र ईश्वरादि ध्यानं भवति। यथा विष्णुः शिवः इत्यादि, अतः सगुणं तत् विद्यते। परन्तु अयं समाधिः शब्द साहाय्येन दृश्य साहाय्येन इति। शब्द साहाय्येन दृश्य साहाय्येन इत्युक्ते यत्र बाह्यं यदस्ति, बाह्य विषयाः, चित्तधर्माः, मनोधर्माः, बुद्धिधर्मो वा इति यदुच्यते, अथवा ये केऽपि बाह्याः विषयाः सन्ति, इन्द्रिय विषयाः, तान् विषयान् अधिकृत्य यदा विचारः क्रियते, तान् विषयान् अधिकृत्य यदा विचारः क्रियते, तदा अपि विचारकर्ता मुख्यतः तु अहमेव अस्मि, परन्तु तत्र अहं तेषां सर्वेषां दृश्यानां विषयानां साक्षित्वेन कूटस्थत्वेन अस्मीति। अतः अहं साक्षित्वेन अस्मि इति विचारः। शब्दानुविद्ध समाधिः इत्युक्ते अहमेव सर्वदृश्यानां यः साक्षी अस्मि सः अहं, तस्य एव शब्दान् अधिकृत्य विचारः क्रियते। इत्युक्ते स्वरूपतः अहं कः इति। आहत्य किमस्ति, अस्माकं पुरतः यत्किमपि अस्ति तदधिकृत्य एव अहं तेषु पृथक् अस्मि। इत्युक्ते तत् यत् अधिकृत्य यत्र यत्र मम तादात्म्यं भवति तदहमस्मि इति अनात्मानम् अधिकृत्य भवति, तत्सर्वं पृथक् कृत्य आदौ आत्मनः विषये दर्शनम्। इत्युक्ते अहम् एवमिति, अनन्तरम् अहमेव इति, अहमेवमिति, अहमेव इति, एषा स्थितिः यदा भवति, अहमेव इति यदा स्थितिः भवति इत्युक्ते
तत्र न तु शब्दरूपवृत्तयः भवन्ति न च दृश्यरूपवृत्तयः भवन्ति। दृश्याः अपि न भवन्ति शब्दाः अपि न भवन्ति इत्युक्ते शब्दरूपवृत्तिरपि न भवति। या कापि वृत्तिः अस्ति सा वृत्तिः शब्दरूपा भवत्येव, यतोहि तस्य कश्चन अर्थः भवति। सः स्वार्थं प्रतिपादयति। अतः वृत्तिः इति शब्दरूपं विना न भवति एव। यथा ब्रह्माकारा वृत्तिः भवति तर्हि अहं ब्रह्मास्मि इति शब्दरूपता भवति। एवमेव अहं सत्स्वरूपः अस्मि तर्हि सत्स्वरूपवृत्तिः, अहम् आनन्दस्वरूपः अस्मि आनन्दस्वरूपवृत्तिः, अहं ज्ञानस्वरूपः अस्मि ज्ञानस्वरूपवृत्तिः। अतः आनन्दस्वरूपवृत्तिरपि यत्र वृत्तित्वेन न तिष्ठति केवलं स्वरूपमेव तिष्ठति। तथैव सुखरूपवृत्तिरपि यत्र वृत्तित्वेन न तिष्ठति केवलं सुखरूपः एव इति अहमेव तद् इति तिष्ठति। एवं ज्ञानविषये अपि एवं यदा वृत्तिः भवति तदा एव सा वृत्तिः। इत्युक्ते कथं? तदानीं किम् अस्माभिः अवलोक्यते? समग्रं ब्रह्माण्डं समग्रं दृश्यं यदस्ति तद् मम सत्तायाः एव विवर्तमस्ति। यथा समुद्रे जलं तदेव जलं समुद्राकारत्वेन यद् दृश्यते तदेव जलं तरंगत्वेन दृश्यते वीचित्वेन दृश्यते। वीचिः तरंगः तदेव जलं बुद्बुदत्वेन दृश्यते तदेव जलं फेनत्वेन भी दृश्यते। अतः आहत्य किमस्ति? तस्य जलस्य एव भिन्न भिन्न रूप दर्शनमदस्ति तद विवर्तः एव तदुच्यते विवर्तम्। अर्थात जलस्य एव विपरीत वर्तनमस्ति भिन्न भिन्न रूप दर्शनमस्ति अस्ति तो जलमेव। अतः संपूर्णं ब्रह्मांडं सृष्टिः संपूर्णं एतदस्ति तद मम एव विवर्तमिति। इत्युक्ते ब्रह्म चैतन्यमेव एवं भिन्न भिन्न रूपेण भासते। यदा तरंग रूपेण जलं भासते तदा तरंगमिति किम्? तरंगमिति केवलं नाम एकं रूपं च, नाम रूपं विहाय नान्यत् किमपि जलमेव इति। यदा बुद्बुदत्वेन भासते तदा किमस्ति? नाम रूपमात्रमेव पृथक् इति दृश्यते। नाम रूपं यदस्ति तदा नाम च रूपं तत्तु मिथ्या एव अस्ति। वाचारम्भणं विकारो नामधेयं मृत्तिकेत्येव सत्यम्। अर्थात केवलं वाक् आरम्भः एव अस्ति तदेकं किमपि नाम तावदेव अस्ति इति। एवमेव पश्यामः चेत् ब्रह्माण्डे एतत् सर्वमपि किमस्ति? एतत् सर्वमपि केवलं वाचारम्भणम् अस्ति। इत्युक्ते मम एव विवर्त रूपम् अस्ति एवं भिन्न भिन्न रूपेण विवर्तत्वेन एवं भासते। तथैव यत्किमपि ज्ञानम् इति एतत् प्रतिपदार्थं यत्किमपि यः बोधः अस्ति ज्ञानम् अस्ति तत् किमस्ति? मम एव चित्तस्य स्फुरणमस्ति। मम एव चित्तं तद्रूपेण स्फुरति तावदेव। एवमेव यत्किमपि आनन्दमस्ति सुखमस्ति तत् किमस्ति? मम एव आनन्दस्य उल्लासः अस्ति। अतः मम एव सत्तायाः विवर्तं मम एव चित्तस्य ज्ञानस्य एतत् स्फुरणं मम एव आनन्दस्य एतत् सर्वम् उल्लासः इति। एवं यदा अस्माकं ध्यानावस्था एवं ध्यानावस्थायां यदा एवं अवस्था प्राप्यते स्थिति प्राप्यते तदा सा अवस्था एव अस्माकं पूर्ण ध्यानावस्था भवति। इत्युक्ते यत्किमपि बाह्यं सर्वं दृश्यते तत् सर्वं किमस्ति?
अधिष्ठान चैतन्य मात्रमेव स्थिति अस्माभिः तत्र बोद्धव्यं भवति। सुवर्णः अस्ति, तस्य एव सुवर्णस्य कंठहारः, तस्य एव सुवर्णस्य मुद्रिका अंगुलीयकं, तस्य एव सुवर्णस्य इत्युक्ते तस्मादेव सुवर्णात् यदा अंगुलिका निर्मीयते, अंगुलीयकं निर्मीयते, कंठहारः वा निर्मीयते, कर्णबुट्टी वा निर्मीयते, सीमान्तं वा निर्मीयते, कर्णलोलकं वा निर्मीयते, नासाभरणं वा निर्मीयते, अथवा अन्यानि यानि अपि आभरणानि सन्ति, भिन्न भिन्नानि आभरणानि यत्किमपि निर्मीयते, तत्र पश्यामः चेत् कंठहारः इत्युक्ते किं? सुवर्णमात्रमेव। अंगुलीयकम् इत्युक्ते किं? सुवर्णमात्रमेव। भिन्न भिन्न यानि नामानि सन्ति तानि एतस्येव सुवर्णस्य एकः यः आकारः प्रदत्तः तस्य अमुकं नाम इति इतः परं वयम् एतत् इति वदिष्यामः। एवं कृत्वा तत्र वाचारम्भणम् अभवत्, वाक् आरम्भः। अन्ततो गत्वा किमस्ति? सुवर्णमात्रमेव अस्ति। एवमेव यत्किमपि भिन्नं भिन्नं दृश्यते तत्सर्वं वस्तुतः किमस्ति? एतस्मिन् ब्रह्म रूपे एव तस्य तस्य भिन्न भिन्न रूपाणां विवर्तमस्ति। इत्युक्ते तस्मिन् ब्रह्मणि एव यथा तस्मिन् सुवर्णे एव अंगुलीयकम् इति, तथैव तस्मिन् ब्रह्मणि एव पर्वतः इति, नद्यः इति सन्ति, तथैव देहाः सन्ति, देहेषु वैविध्यमस्ति, पशवः प्राणिनः, एतत् सर्वमपि यत्किमपि भिन्न भिन्नम् अस्ति तत्र तत्सर्वं किमस्ति? वस्तुतः तु अधिष्ठान चैतन्य मात्रमेव, नान्यत् किमपि। इत्येव बोधः यदा निरन्तरं भवति तदा बाह्यदेशे यत्किमपि अस्ति, बाह्यदेशस्थ यः कोऽपि विषयः सः सर्वः अपि मम एव विवर्तरूपः इति तदा अवबुध्यते। एषा एव तत्र स्थितिः इति अवगन्तव्या भवति। इत्युक्ते एतदर्थमेव कठोपनिषदि उच्यते दृश्यते त्वग्रया बुद्ध्या सूक्ष्मया सूक्ष्मदर्शिभिः तदेव द्रष्टव्यमस्ति। एतदेव केनोपनिषदि उच्यते प्रतिबोधविदितं मतम्। इत्युक्ते प्रतिबोधं यत्किमपि अस्माभिः अवगम्यते तत्सर्वं किमस्ति? तत् मम एव ज्ञानस्वरूपम् इति, अहमेव तद्रूपेण प्रतिभामि। पुनः प्रतिज्ञानं मम सिद्धिः अस्ति, अहमस्मि इति आत्मनः सिद्धिः अस्ति। आत्मानं विना ज्ञानं कथं सम्भवति? चैतन्यता चैतन्यमस्ति चेदेव बोधः सम्भवति। यथा बोधः न इत्युक्ते बोधः यः सम्भवति तत् चैतन्यस्य एव चित्तस्फुरणा अस्ति, चित्तस्य स्फुरणा इति। एवं एषा या स्थितिः अवस्थितिः इतोपि किंचित स्पष्टतया बोद्धव्यं चेत् नाम रूपं च एतद्यदस्ति तत् निरन्तरं भिन्नं भिन्नं भवति, परिवर्त्यते, पृथक् पृथक् अस्ति, परन्तु तस्य सत्ता एका एव अस्ति। उदाहरणं यथा घटः, घटस्य सत्ता, घटः सन्, पटः, पटस्य सत्ता, पटः सन्, तथैव यत्किमपि वस्तु अस्ति, पुस्तकं, पुस्तकस्य सत्ता, पुस्तकं सत्,
इत्युक्ते पुस्तकम् अस्ति, घटः अस्ति, पटः अस्ति, पर्वतः अस्ति, वृक्षः अस्ति, मनुष्यः अस्ति, मानवः अस्ति, स्त्री अस्ति, पुरुषः अस्ति, महिला अस्ति, बालकः अस्ति, सिंहः अस्ति। किमपि पश्यामः चेत् तस्य अस्तित्वम् एव अस्ति। सत्तास्फुरणं, सत्तास्फुरणमेव अस्ति तस्य वस्तुनः बोधः। अतः एतत् अस्ति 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 सर्वपदार्थेषु निरन्तरं तदेव अस्ति ब्रह्मस्वरूपबोधः। इत्युक्ते तदेव चैतन्यं, चैतन्यस्य तत्र यत् अस्तित्वमस्ति तत् चैतन्यस्य एव सत्ताकम् अस्ति, सत्ता अस्ति, तदेव सत्ता, तदेव बोधः। पटः इत्युक्ते वस्त्रं, पटः घटः अस्ति वा नास्ति, घटः पटः अस्ति वा नास्ति, घटः पटः नास्ति, पटः घटः नास्ति। अतः घटः भिन्नः, पटः भिन्नः। यत्किमपि भिन्नत्वं दृश्यते, भेदः दृश्यते। यथा सिंहः गजः, सिंहः गजः नास्ति, गजः सिंहः नास्ति, परन्तु सिंहः अस्ति, गजः अस्ति। एतद् यत् पृथक्त्वमस्ति तदेव अस्ति उपाधिः। उपाधि परिवर्त्यते, उपाधि मिथ्या अस्ति, तदेव दृश्यं, दृश्यं परिवर्त्यते, दृश्यं मिथ्या अस्ति। यत्किमपि अस्ति वास्तविकं तद् अस्ति एव। घटः सन् पटः सन् अथवा सन् घटः, संस्कृतभाषायाम् एवं प्रयोगः भवति। सन् घटः, सन् पटः। सन् इति पुल्लिङ्गे, स्त्रीलिङ्गे चेत् सति भवति, नपुंसकलिङ्गे चेत् सत् भवति। अतः एतद् यदस्ति सन् सत् तदेव अस्ति सत्ता। तदेव अत्र सूचितं हृदि इव बाह्यदेशे अपि यस्मिन् कस्मिंश्च वस्तुनि यत्किमपि वस्तु भवतु, यत्किमपि भवतु, तत्र यथा हृदये अस्माभिः पूर्वम् अवलोकितं तथैव बाह्यदेशे अपि ये विषयाः सन्ति, दृष्टिगोचराः विषयाः, नेत्रे उद्घाट्य उत नेत्रे निमील्य, ये केऽपि विषयाः, विषयाः इत्युक्ते अत्र आकारत्वेन, नामत्वेन, रूपत्वेन ये केऽपि विषयाः आगच्छन्ति ते सर्वेपि विषयाः। तेषु सर्वेषु विषयेषु यस्मिन् कस्मिंश्च वस्तुनि तेषु सर्वेषु विषयेषु किमस्ति? सन्मात्रात् नामरूप पृथक्कृतिः एव एषः समाधिः अस्ति। सन्मात्रा, सन्मात्रात् अर्थात् घटः सन्। इदानीं घटः सन् इति सन्मात्रात् किं पृथक् करणीयमस्ति? अस्ति इति सन् सत्ता, ततः पृथक् किं करणीयं? नाम रूप पृथक्कृतिः। इत्युक्ते घटः सन् इत्यत्र घटः इति नाम, घटस्य एकं रूपं, रूपं दृष्ट्वा एव घटः इति उच्यते। नाम रूप एतद्वयं मिथ्यास्ति, एतद्वयं पृथक्कृत्य अनन्तरं पृथक् कुर्मश्चेत् किं तिष्ठति? केवलं सन् अस्ति इति तिष्ठति। अतः अस्ति इति तदेव अस्ति ब्रह्म रूपम्। अस्ति इति तदेव चैतन्यम्, चैतन्यम् एव ब्रह्म, तदेव आत्मा। आत्मा इत्युक्ते अहम् इत्येव यस्य कृते अत्र आत्मा इति पदप्रयोगः अस्ति, तद अहम्। अतः पृथक् कृतं चेत् अन्ततो गत्वा किमवशिष्टं? सर्वमपि माइनस् कृतं चेत् अहम् एव। इतः परं किं पृथक् करणीयमस्ति? किमपि पृथक् करणीयं नास्ति।
किं कार्यं करणीयमस्ति, किमपि कार्यं करणीयं नास्ति। स्वरूपे यदा अवस्थानमस्ति चेत् न बुभुक्षा, न तृषा, न अपेक्षा, न आकांक्षा, न कामः, न कामनिमित्तं संकल्पः, न संकल्पनिमित्तं पूर्तिः। इत्युक्ते कर्माणि, कर्मनिमित्तं साधनानि, न च तदर्थं क्रियाः, न च तेषां फलं, न च तेषां भोगः। इत्युक्ते संपूर्ण अविद्यायाः एषा या परंपरा, एषः यः परिवारः अस्ति, सः परिवारः एव बहिर्भवति। यतोहि स्वरूपे किमस्ति, न तु मम जन्म, न च मम मरणम्, अहं स्वयं पूर्णः अस्मि। येषु केषु पदार्थेषु सुखरूपता दृश्यते तद् अहमेव, मम एव सुखरूपतायाः तत्र दर्शनम्। येषु केषु पदार्थेषु नित्यत्वं दृश्यते तदहमेव, मम एव नित्यतायाः दर्शनम्। एवं तत्र चिन्त्यते चेत् केवलं कः अवशिष्यते, अहमेव अवशिष्यते। अतः एतदेव उच्यते नाम रूप पृथक्करणम्। कुतः? सन्मात्रात्। सन् इत्युक्ते सत्, तदेव सत्ता, ब्रह्म सत्ता चैतन्यम, तस्मात् पृथक्करणमेव एषः चतुर्थः समाधिः उक्तः इति अस्माभिः दृष्टमासीत्। पुनः किञ्चित् तस्य स्मारणं कृतं, विचारितं च। इतः परं पंचमः समाधिः निरूप्यते। अखण्डैकरसं वस्तु अखण्डैकरसं वस्तु सच्चिदानन्दलक्षणम् सच्चिदानन्दलक्षणम् इत्यविच्छिन्नचिन्त्येयम् इत्यविच्छिन्नचिन्तेयम् समाधिर्मध्यमो भवेत्। समाधिर्मध्यमो भवेत्। अखण्डैकरसं वस्तु सच्चिदानन्दलक्षणम् सच्चिदानन्दलक्षणम् इत्यविच्छिन्नचिन्तेयम् समाधिर्मध्यमो भवेत्। अखण्डैकरसं वस्तु सच्चिदानन्दलक्षणम् इति अविच्छिन्न चिंता इयं मध्यमः समाधिः भवेत्। अखण्डैकरसं, न खण्डम् इति अखण्डम्, अथवा न खण्डः इति अखण्डः। अखण्डश्च एकरसश्च अखण्डैकरसः तम् अखण्डैकरसम्। इत्युक्ते यदा एका एव वृत्तिः भवति तदा तस्याः वृत्तेः यः आनन्दः अस्ति, रसः अस्ति, एकः एव भवति। जिह्वायां यदि निरन्तरं मधु तिष्ठति तर्हि कटु इति अनुभूति भवेत्, उत आम्लः इति आम्लम् इति अनुभूति भवेत्। कीदृशी अनुभूति भविष्यति? माधुर्यस्य।
मुद्रणस्य स्थगनं करोति किम्? वस्तु अत्र अत्र प्रचलति स्म। अखण्डैकरसम् इत्युक्ते न खण्डः इति अखण्डः, अखण्डश्च एकरसश्च इति अखण्डैकरसौ तम् एक इत्युक्ते अखण्डं च एकरसं च अखण्डैकरसम्। अखण्डैकरसः यस्मिन् वस्तुनि तद् वस्तु अखण्डैकरसं वस्तु इत्युक्ते खण्डः कदा भवति? यदा वृत्तिभेदः भवति। वृत्तिभेदः इत्युक्ते मनसि भिन्न भिन्न विषयाः भवन्ति। इत्युक्ते अंतःकरणस्य वृत्तीनां परिवर्तनं भवति। यथा उदाहरणं यथा जिह्वायाः उपरि शर्करा स्थाप्यते चेत् मधुररूपवृत्तिः भवति, मधुरावृत्ति। जिह्वायाः उपरि निम्बुरसः अथवा तिन्त्रिणी वा स्थाप्यते अथवा अपक्वम् आम्रम् इति स्थापितं भवति चेत् आम्लरसरूपवृत्तिः भवति। जिह्वायाः उपरि निम्बपत्रं वा निम्बवृक्षस्य शाखा वा तस्य रसः स्थापितः चेत् कटु भवति, कषायः वा इति। मरीचिका स्थाप्यते चेत् मरीचिकायाः यः रसः तस्य अनुभूतिः। एवं जिह्वायाः उपरि यदा यदा पदार्थ परिवर्तनं भवति तदा तदा तत्र वृत्तेः परिवर्तनं भवति। एवमेव मनसः अपि वृत्तिः अस्ति। जिह्वा इत्यादि इन्द्रियादि विषयः कदाचित् स्त्री रूप दर्शन वृत्तिः, कदाचित् पुरुष रूप दर्शन वृत्तिः, कदाचित् धेनुवादि पशु रूप दर्शन वृत्ति, कदाचित् शुकादि मयूरादि पक्षी रूप दर्शन वृत्तिः, कदाचित् सागर दर्शनम् अतः तद्रूप वृत्तिः, कदाचित् पर्वत दर्शनम् तद्रूप वृत्तिः, कदाचित् हिमदर्शनम् हिमरूप वृत्तिः। एवं चक्षु इंद्रियेण अथवा चक्षुभ्यां यद्यत् पश्यामः तत्तत् तत्तत् इत्युक्ते तद्रूप वृत्तिः भवति। अत्र एकेन इन्द्रियेण एवं वृत्तिभेदः अस्माभिः दृष्टः। यदि इन्द्रियद्वयं कार्यं करोति चेत् दर्शनमपि क्रियते स्पर्शः अपि क्रियते। भिन्न भिन्न दर्शनं भिन्न भिन्न स्पर्शः अतः भिन्न भिन्न स्पर्श रूप वृत्तिः। इत्युक्ते उष्णं वा शीतं वा कर्कशं वा कोमलं वा इति स्पर्शद्वारा, कठोरं वा द्रवरूपं वा एवं स्पर्शवृत्तिः। तथैव एतानि सर्वाणि इन्द्रियाणि इन्द्रियाणां पृष्ठतः मनः अस्ति। अतः इन्द्रियाणि पृथक् पृथक् सन्ति, अतः पृथक् पृथक् कर्मभिः तेषाम् अनुभूतिः। परन्तु मनः तु एकमेव। मनः सर्वेषां पृष्ठतः अस्ति, अतः सर्वं समकाले अनुभवितुं शक्नोति। यस्य इन्द्रियस्य पृष्ठतः मनः यस्मिन् समये अस्ति तस्य इन्द्रियस्य यत् क्रियाकलापं सर्वं मनः अनुभवति। अतः मनोवृत्ति परिवर्तनं भवति। यदि मनसि भिन्न भिन्न वृत्तयः सन्ति तर्हि भिन्न भिन्न वृत्तीनाम् अनुभवः भवति। परन्तु अत्र तु अस्माभिः ध्यानक्रियायां किं कृतं? प्रथमं
दृश्यरूपयाः याः कामः क्रोधः हर्षः अथवा ये केऽपि विक्षेपाः सन्ति तान् सर्वान् विक्षेपान् स्वीकृत्य एतान् सर्वान् अपि विक्षेपान् एताः सर्वाः याः वृत्तयः ताः सर्वाः वृत्तिः वयं कथं दृष्टवन्तः तासां सर्वासां वृत्तीनाम् अहं साक्षी अस्मि। वृत्तयः गच्छन्ति आगच्छन्ति परन्तु द्रष्टा अहं साक्षित्वेन इति दृष्टमासीत्। द्वितीय समाधि द्वारा अस्माभिः विचारितम् इत्युक्ते यदा यदा विपरीत भावना भवति आत्मानं प्रति देहम् अधिकृत्य मनः अधिकृत्य बुद्धिम् अधिकृत्य तदा तदा नाहं देहः देहधर्मान् सर्वान् परित्यज्य नाहं मनः मनसा धर्मान् सर्वान् परित्यज्य नाहं बुद्धिः बुद्धेः धर्मान् सर्वान् परित्यज्य स्वतः स्वयमेव स्वस्य स्वरूपे स्थितिः अवस्थानमिति अहं कः इति अहं पूर्णः अहं नित्यः अहं शुद्धः अहं बुद्धः अहं मुक्तः नित्य बुद्ध मुक्त स्वभावोऽहम् इति अहम् असंगः अहं द्वैतवर्जितः इति रूपेण चिन्तयित्वा तत्र सा वृत्तिः अस्माभिः एका एव वृत्ति ब्रह्माकार वृत्ति स्थापिता। आरंभे सर्वविषयाणां निराकरणं कृतं साक्षित्वेन अनन्तरं साक्षिणी अपि अनात्मनां सर्वेषां तिरस्कारः कृतः। इदानीं केवलम् अहं सच्चिदानंद स्वरूपः इति ब्रह्म एव अहमस्मि इति चिन्तितम्। एवं चिन्तयित्वा प्रथम समाधि द्वारा द्वितीय समाधि द्वारा सर्व निराकरणं कृत्वा यथा अन्तः हृदय देशे तथैव बहिरपि इदानीं ये विषयाः सन्ति तेषामपि निराकरणं क्रियते। अन्ततो गत्वा प्रयत्नेन किं साधितं भवति एकमात्रम् एव ब्रह्मरूप वृत्तिः। यदा ब्रह्मरूप वृत्ति निरन्तरम् इत्युक्ते अन्य वृत्तीनां तत्र विक्षेपः नास्ति। अन्य वृत्तीनां विक्षेपः न भवति तदा इयं वृत्तिः कीदृशी अस्ति इयम् अखण्डैकरसं वृत्तिः अस्ति इत्युक्ते निरन्तरम् एकरसरूपेण इत्युक्ते तैलधारावत् यथा घृतधारावत् अथवा स्रोतसः धारावत् नदी धारावत् एवं एषा स्थितिः यदा प्राप्यते अखण्डैकरसं वस्तु भवति। वस्तु इत्युक्ते परमात्मा ब्रह्म तत् कीदृशमस्ति सच्चिदानंद लक्षणम् सच्चित् आनंद स्वरूपम्। एवं अविच्छिन्न चिंता चिंता इत्युक्ते चिंतनम् एवमेव निरन्तरं यदा चिंता क्रियते इत्युक्ते चिन्तनं क्रियते तदेव ध्यानं। ध्येय इति धातुः अस्ति। धात्वर्थः कः ध्येय चिन्तायाम् तस्मादेव ध्यानं भवति। चिन्तायाम् इत्युक्ते बाह्य विषयाणां चिन्तनं करोति चेत् बाह्य विषय ध्यानं भवति। आत्मनः चिन्तनं करोति चेत् आत्मविषयकं ध्यानं भवति। अतः एवं निरन्तरं चिन्तनं क्रियते। सच्चित् आनंद लक्षणम् इत्युक्ते स्वरूपं सच्चित् आनंद स्वरूपम् अखण्डम् एकरसं वस्तु कथं चिन्त्यते अविच्छिन्नतया इत्युक्ते निरन्तरं यदा चिन्त्यते चिन्तनं क्रियते तदा अयं कतमः समाधिः
पंचमः अयं पंचमः समाधि भविष्यति। अत्र मध्यमः इति उक्तः अस्माभिः क्रमशः विचार्यते चेत् मध्यमः इत्युक्ते एकं द्वे त्रीणि कृत्वा एकं पुनः एकं द्वे त्रीणि कृत्वा द्वितीयं यदा द्वितीयस्य वर्णनं क्रियते तर्हि द्वितीये एकस्य वर्णनम् अभवत् अतः द्वितीय इति मध्यमः क्रमशः पश्यामः चेत् पंचमः समाधिः अभवत् अयं पंचमः समाधिः अयं द्वितीयः समाधिः भवेत् इति अयं द्वितीयः पंचमः समाधिः इत्युक्ते शब्दानुविद्ध बाह्य देशे शब्दानुविद्ध सविकल्पक समाधि इति उच्यते। शब्दानुविद्ध सविकल्पक समाधि इत्युक्ते अत्रापि प्रतिवृत्तिं विचारः क्रियते सर्वासां वृत्तीनां निराकरणं कृत्वा अनन्तरम् एकमात्रं यदा ब्रह्माकार वृत्ति भवति तदा तत्रापि अविच्छिन्नतया तस्मिन् तत्रापि किं कृतं सर्वेषां विषयाणाम् अस्माभिः नाम इत्युक्ते परमात्म स्वरूपतः सन्मात्रातिक्ते परमात्म स्वरूपतः सर्वासां वृत्तीनाम् इत्युक्ते सर्वासां विषयाणां यदा निराकरणं कृतम् इत्युक्ते नाम रूप निराकरणं कृतं तदा स्वरूपतः किमवशिष्यते अहमेव इति अतः तद अहमरूप चिंतनं ध्यानं तदेव अत्र उच्यते शब्दानुविद्ध शब्दैः अहमिति अहं सत्स्वरूपः अहं चित्स्वरूपः अहम् आनन्दस्वरूपः सन्मात्रः अहम् इति नाम रूप पृथक्करणं कृत्वा सन्मात्र रूपावस्थानम् इत्युक्ते अत्रापि चिन्तनं तदेव अस्ति यदा तत्र आसीत् तत्र अन्तः हृद्देशे आसीत् अत्र बहिः परन्तु बाह्य विषयान् स्वीकृत्य पश्यामः चेत् यत्र यत्र अस्माकं तादात्म्यमस्ति मनसि तादात्म्यं बुद्धौ तादात्म्यम् अतः तादात्म्यम् अधिकृत्य तेषां पृथक्करणं विषयान् अधिकृत्य सर्ववृत्तीनां पृथक्करणम् एवं कृत्वा अन्ततो गत्वा एतदेव अहं सच्चिदानन्दस्वरूपः इति एतद् यदवस्थानं भवति निरन्तरं तदेव चिन्तनं भवति अतः अयं शब्दानुविद्ध सविकल्पक समाधि भवति बाह्य देशे एतत् एकम् उक्त्वा इदानीं पुनः अन्तिमः समाधिः इत्युक्ते एतस्य द्वितीयस्य भागस्य प्रथमभागः कः आसीत् हृद्देशे इदानीं द्वितीयः भागः कः अस्ति बाह्यदेशे निर्विकल्पक समाधि वर्णनं करोति निर्विकल्पक समाधि वर्णनम् इत्युक्ते प्रथमं यत् वर्णनम् आसीत् तदेव वर्णनम् अत्रापि भविष्यति यतोहि निर्विकल्पक समाधौ विकल्पाः न सन्ति अतः समाधिः एकसमानता एव भवति परन्तु अत्र उल्लेखः करणीयः अतः अग्रिमश्लोकः आरभ्यते श्लोकस्य उच्चारणं कुर्मः स्तब्धी भावो रसास्वादात् इयः पूर्ववन्मतः एतैः समाधिभिः षड्भिर् नयेत् कालं निरन्तरम्
समाधिः तब्धि भावः रसास्वादात् तृतीयः पूर्ववन्मतः एतैः समाधिभिः षड्भिः नयेत् कालं निरन्तरम्। रसास्वादात् स्तब्धि भावः रसास्वादात् स्तब्धि भावः तृतीयः पूर्ववन्मतः एतैः षड्भिः समाधिभिः निरन्तरं कालं नयेत् इति। रसास्वादात् स्तब्धि भावः अत्र ब्रह्मैक रसः अस्ति अखण्डैक रसः अस्ति। अस्माभिः पूर्व समाधिषु दृश्य रूपेण ये विषयाः आसन् तान् सर्वान् विषयान् दूरीकृत्य साक्ष्य रूपेण अहमेव इति कूटस्थः अपरिवर्तनीयः अपरिवर्त्यः इति तथा च बाह्य देशे अपि ये विषयाः सर्वाः देश भिन्न भिन्न यद् दर्शनम् आसीत् तद् भिन्न दर्शनम् इत्युक्ते नाम रूप दर्शनं तद् मिथ्या एव। वास्तविकतया तु अधिष्ठान चैतन्यमेव इति चिन्तनं कृतम्। अन्ततो गत्वा इदानीं मनः अत्र तत्र विषयेषु धावनं न करोति। बुद्धिः अपि एकमेव कार्यं करोति केवलं स्वरूप चिन्तनं स्वरूपे अहमिति तदेव एका एव वृत्तिः भवति। इत्युक्ते एतावता ब्रह्माकार वृत्तिः यदा आसीत् अहं ब्रह्मास्मि वृत्तिः यदा आसीत् तदा आनन्दस्य स्फुरणा भवति स्म सुखेन स्थितिः आसीत्। यतोहि ये बाह्य विषयाः सन्ति मिथ्या विषयाः ते मिथ्या विषयाः एव मनसि दुःखम् उत्पादयन्ति स्म। कदाचित् सुखमिव आभासमात्रमेव भवति स्म। इदानीं सा समस्या तु निर्गता। इदानीं केवलं स्वरूपे अवस्थानमस्ति। बाह्य विषयाः न सन्ति अतः बाह्य चिन्ताः टेन्शन् अपि नास्ति। अतः इदानीं चिन्तामुक्तः चेत् प्रसन्नः। यदा कदापि वयं यं कमपि जनं पश्यामः सः प्रसन्नः कदा भवति? यदा चिन्तामुक्तः भवति। चिन्ता कदा भवति? बाह्यकार्यदृष्ट्या एव चिन्ता भवति। किमपि करणीयमस्ति, किमपि विचित्रं जातमस्ति, काचित् घटना जाता अस्ति, दुर्घटना जाता अस्ति, अथवा बहु प्रसन्नता दृश्यते इत्युक्ते बहु हसति बहु हास्यं करोति तदा वयम् आश्चर्येण पश्यामः किमभवत् अद्य इत्युक्ते तत्र दृश्यमानं यत्किमपि चिन्तारूपम् अथवा उत्साहरूपम् अस्ति तत् किमस्ति? तत्र तस्मिन् समये दुःखरूपवृत्तिः अथवा सुखरूपवृत्तिः आनन्दरूपवृत्तिः अस्ति तस्मिन्नेव अभिवृद्धिः इति। तस्मात् दुःखरूपवृत्तिषु अभिवृद्धिः
अथवा आनन्दरूपवृत्तिषु अभिवृद्धिः। विक्षोभः सागरे उपरि भवति, सागरः अन्तः तु शान्तः अस्ति। तथैव बाह्यं यदस्ति तदेव विक्षोभकारणं भवति। अन्तः स्वरूपतः तु परमात्मा शान्तस्वरूपः अस्ति। अतः शान्तस्वरूपता एव तस्य प्रसन्नता अस्ति। इदानीम् अन्ये केऽपि भावाः न सन्ति, वृत्तयः न सन्ति, अतः स्वरूपतः अहं शान्तः इति। तदा सा या शान्तता अस्ति, शान्तरूपवृत्तिः, तस्याः वृत्तेः निरन्तरम् आनन्दरूपस्रोतः अस्ति। इत्युक्ते तस्य आनन्दस्य रसास्वादः तत्र वर्तते। अतः तस्मात् रसास्वादात् इदानीम् एतावता किमस्ति तस्मिन् तत् रसास्वादनं कः करोति? मनः। अतः मनः प्रसन्नम् उच्यते खलु, मनः प्रफुल्लम् उच्यते। यतोहि तस्य आनन्दरूपस्य आस्वादनं मनः करोति। यदा दुःखरूपस्य आस्वादनं करोति तदा मनः दुःखं प्राप्नोति, सुखस्य आस्वादनं करोति चेत् सुखं प्राप्नोति। इदानीम् अत्र मनः सुखस्य आस्वादनं कुर्वन् अस्ति, अतः मनः सुखं प्राप्नोति। यावत् कालपर्यन्तम् अहं सुखम् अनुभवामि अथवा किमपि कष्टं न अनुभवामि इत्युक्ते सुखमेव इति। शान्तस्वरूपता इति तस्याः तत्स्वरूपस्य अनुभूतिः अस्ति इति। अतः तदा यदा एषा अनुभूतिः अस्ति तदा सा एका वृत्तिः अस्ति। सा वृत्ति तत्र तिष्ठति, आनन्दरूपता सुखस्वरूपता इति। अतः आनन्दरूपवृत्ति सुखरूपवृत्तिरिति। मनः तस्यां वृत्तौ अस्ति। अतः तावत् कालपर्यन्तम् अस्माभिः किम् उच्यते? ब्रह्माकार वृत्ति अस्ति। अतः ब्रह्माकार वृत्ति यावत् कालपर्यन्तम् अस्ति तावत् कालपर्यन्तम् अहं ब्रह्मास्मि, अहं सुखस्वरूपः इत्यादि बोधः अस्ति। तस्मात् रसास्वादात् यदा मनः स्तब्धीभावं प्राप्नोति, स्तब्धं भवति इत्युक्ते मनः इदानीं स्थिरम् अभवत्। इदानीं मनः यावत् कालपर्यन्तं वृत्तिः अस्ति तदा वृत्तिरूपेण तिष्ठति। इदानीं वृत्ति अभिभूता अभवत् स्वरूपे, अर्थात् तस्मिन् ब्रह्माकारे विलीना अभवत्, लयं प्राप्नोत्। अतः एषा या अवस्था अस्ति सा अवस्था उच्यते स्तब्धीभावः। इत्युक्ते स्तब्धीभावः एतस्य सामान्यः कः अर्थः इत्युक्ते मनसः लीनता। अत्र वयं कमर्थं पश्यामः? मनसः लीनता इति स्तब्धता इति उच्यते। मनसः स्तब्धता, स्तब्धः। सामान्य व्यवहारे अपि वयं बहुवारं पश्यामः, कदाचित् कश्चन स्टक् भवति, तदा एवं करणीयं भवति, कुत्र अस्ति इति अनन्तरम् आगच्छति सः। सा का स्थितिः अस्ति? स्तब्धता अस्ति, सः स्तब्धः, तत्रैव स्टक् अभवत् इति। अतः मनः तत्रैव सा स्थितिः उच्यते मनसः लीनता। अतः रसास्वादात् एतावता किमासीत्? अहं ब्रह्मास्मि। एतस्मात् पूर्वं किमासीत्? अहं नागलक्ष्मी।
अतः तदानीं किं करणीयं भवति स्म? नागलक्ष्मी इति कस्य नाम? नागलक्ष्मी इति एतस्य देहस्य नाम। कदा प्राप्तं? यदा जन्म अभवत् अनन्तरं पितरः नागलक्ष्मी इति नामकरणं कृतवन्तः। एतस्मात् पूर्वम् अपि जन्म आसीत्, तदानीं भिन्नं नाम आसीत्। तस्मात् पूर्वम् अपि जन्म आसीत्, तदानीं भिन्नं नाम आसीत्। भिन्नः देहः भिन्नं नाम, भिन्नः देहः भिन्नं नाम, भिन्नः देहः भिन्नं नाम। एवमेव इदानीम् एवम् अहं पश्यामि चेत् मम किं नाम? किमपि एकं स्थिरं नास्ति इत्युक्ते तत् सत्यं नास्ति। अतः नाम इति देहस्य, नाहं देहः। अनन्तरं पुनः मनसि कश्चन विचारः उद्भूतः। पुत्रेण विद्यालयः गन्तव्यः अस्ति अथवा कार्यालयः गन्तव्यः अस्ति अथवा तस्य समाचारः प्राप्तः, पुनः तस्मिन् विषये विचारः कृतः। विचारं कृत्वा किं प्राप्तम्? असङ्गोऽहम्। सर्वेपि सम्बन्धाः देह सम्बन्धाः सन्ति। वस्तुतः वास्तविकतया तु अहं देहः नास्मि। अहं तु सर्वदेहेभ्यः अपि असङ्गः। इत्युक्ते स्थूल सूक्ष्म इत्यादि देहेभ्यः अहम् असङ्गः एव। असङ्गोऽहम्। सर्वेषां देहानाम् अहं साक्षी। स्थूल देह व्यवहाराणां साक्षी, सूक्ष्म देह व्यवहाराणां साक्षी, कारण देह व्यवहाराणां साक्षी। कारण देहे व्यवहारः नास्ति, अतः व्यवहाररहितस्य साक्षी। अतः अहं तु पृथगेव इति एवं विचारः क्रियते स्म। अतः तत्र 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 विचार प्रयत्नेन आयासेन स्वरूपावस्थान स्थितिः क्रियते स्म। इदानीं किम् अभवत्? इदानीं तेषां केषां प्रयत्नानाम् आवश्यकता नास्ति। इदानीं मनः अपि अत्र तत्र अन्यत्र कुत्रापि न गच्छति। केवलं रूपचिन्तनं करोति। रूपचिन्तनं कृत्वा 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 तस्मिन् स्वरूपे आत्मस्वरूपे लयं प्राप्नोति। अतः मनसः लयता योच्यते। तस्मात् रसास्वादात् एतावता यद् अनुभवं करोति स्म तस्माद् अनुभवात् स्तब्धः स्तब्धीभावः प्राप्तः। वयं सामान्यतः 1 घण्टामपि अर्धघण्टामपि यदा ध्यानं कुर्मः, योगवर्गेषु प्रायः ध्यानं किञ्चित् पाठयन्ति, कारयन्ति। तस्मिन् समये किञ्चित् कालं यदा स्थित्वा 15 निमेषान् वा स्थित्वा यदा वयम् उत्तिष्ठामः तदानीं बहु सुखानुभूतिः भवति। मुखे एकः उत्तमः आनन्दः अनुभूयते, शान्तिः भवति। वृथा मनसि विचाराः न भवन्ति। रागः द्वेषः किमपि न भवति, सर्वेषां कृते समानरूपता भवति। यदि मनः एवं निरन्तरं तस्मिन् अस्ति चेत् कीदृशी स्थितिः भवति? तत् सामान्यं केवलं बिन्दुमात्रमेव दृष्टमासीत्, न तु आस्वादितम् इतोपि। यदि आस्वादः कृतः चेत् कथं रूपं भवेत्, का स्थितिः भवेत्? एषा स्थितिः तत्र भवति। इत्युक्ते एतस्मिन् समये सर्वेपि विकल्पाः न तिष्ठन्ति, गच्छन्ति। एषा स्थितिः। अतः एतां स्थितिमेव उच्यते अखण्डैकरसस्थितिः यदा अस्ति सच्चिदानन्दलक्षणम् इति यदुक्तमासीत्। इत्युक्ते कथं? प्रयत्नेन चिन्त्यते। यथा उच्यते आज्यधारया स्रोतसा समम् सरलचिन्तनं विरलतः परम्। उपदेशसारमस्ति। आज्यधारया घृतधारया स्रोतसा समम्, यथा स्रोतः नदीधारावत् सरलचिन्तनमस्ति। इत्युक्ते तदर्थं कोऽपि प्रयासः नापेक्षितः। मनः न गच्छति, गच्छति चेत् आनेतव्यं खलु, न गच्छति। एतादृशं यत् चिन्तनं सुखरूपं चिन्तनम् आसीत्, तस्मादपि तत्र मनः यत् आस्वादनं करोति स्म तस्मादपि मनः इदानीं लयं प्राप्नोति।
लीनं भवति। एषा या स्थितिः अस्ति अयं समाधिः निर्विकल्पकः समाधिः उच्यते। कः निर्विकल्पकः समाधिः? शब्दानुविद्ध निर्विकल्पक समाधि बाह्य देशे इति। एवं षट् समाधयः अभवन्। एतस्मिन् विषये अनन्तरं विचारयामः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरि ओम श्री गुरु हरि ओम। धन्यवाद स्वामी। ओम ओम धन्यवादः स्वामी। धन्यवादः स्वामी जी एकं प्रश्नम् अस्ति। हाँ मया अस्ति भाति भेदं सम्यक् न अवगतवती। हाँ सम्यक् न अवगतं। न अवगतं स्वामी जी। अस्तु आगामिनी कक्षायां। धन्यवादः स्वामी जी। धन्यवादः स्वामीजी। ओम नमामि शुभदिनं। नमस्ते नमस्ते एक नमस्ते संशयं प्रष्टुम् अनुमतिः अस्ति वा? किं किं भवतः भगिनि? समये इदानीं किमपि साधनायाः आरम्भः कृतः इति चेत् तत्र प्रगतिः अस्ति वा इति ज्ञातुं किमपि लक्षणं भवति वा? तद् किञ्चित् आरम्भः अभवत् इति स्थित्या एवं स्थितौ प्रगतिः अस्ति वा इति ज्ञातुं किमपि सूचना किमपि लक्षणं तत्र दृश्यते वा? तदर्थमेव उक्तमासीत् खलु प्रतिदिनं किञ्चित् 15 निमेषान् वा आत्मनिरीक्षणं करोति चेत् ज्ञायते। व्यवहाराः न्यूनाः भवन् वा अधिकाः भवन्। एकम्। उद्वेगाः क्रोधः न्यूनः भवतु वा अधिकः भवतु इति। अथवा तथैव अस्ति। पूर्वमपि अहं क्रोधं करोमि स्म, इदानीमपि 10 वारं क्रोधं करोमि, परिवर्तनं नास्ति वा? अस्ति चेत् अधिकं वा न्यूनं वा इति चिन्तनीयम्। अतः सत्संगस्य तत्र एव सम्यक् अनुभूतिः भवति। एवं किञ्चित् अवलोकनीयं भवति। भवति पश्यति चेत् स्वयमेव अवगमिष्यति विचारेषु परिवर्तनम् अस्ति। पूर्वम् आग्रहः भवति स्म, इदानीम् आग्रहः न्यूनः स्यात्। एवमेव भवतु, इदानीं तथा नास्ति। एकवारं द्विवारम् उक्तम्, अस्तु यथा इच्छति करोतु। एवं स्वभावेषु परिवर्तनम् इति तस्य प्रथमं लक्षणम् अस्ति। मनः बहुवारं गच्छति स्म, बहु विषयेषु धावनं करोति स्म, इदानीं बहु विषयेषु धावनं न करोति। द्वितीयं लक्षणं। मनः गतं चेत् न ज्ञायते स्म, घण्टाद्वयस्य अनन्तरं ज्ञातम् अरे कुत्र गत्वा आगतवान्। इदानीं निमेषाभ्यन्तरे क्षणाभ्यन्तरे ज्ञायते मनः तत्र गतमस्ति, अनुक्षणं पुनः वयं स्वीकुर्मः इति आनयामः। एतत् सर्वं कीदृशम् अस्ति? यथा ग्रामेषु पशवः भवन्ति, पशून् चारणाय नयन्ति। अनन्तरं पशवः क्षेत्रे सर्वत्र सन्ति, चरन्ति। सायंकाले पशवः आनेतव्याः खलु गृहं प्रति। अतः तत्र गत्वा एकं दण्डं स्वीकृत्य तेषां पुरतः गत्वा अनन्तरं किञ्चित् अभिनयं कृत्वा उक्त्वा गृहं प्रति आनेतुं किं कुर्मः? चतुर्दिक्षु तान् सर्वान् स्वीकृत्य आनयामः। इन्द्रियाणि अपि तथैव सन्ति, पशुरूपाणि एव सन्ति, चरितुं गच्छन्ति। अतः इदानीम् आनेतव्यं खलु। तत्र गत्वा दण्डं स्वीकृत्य तानि इन्द्रियाणि अपि आनेतव्यानि खलु, पशुवत् इति व्यवहारः। इदानीम् इन्द्रियाणि यथा पूर्वं गच्छन्ति स्म तथा इदानीं गच्छन्ति। पूर्वं न ज्ञायते स्म तथा इदानीमपि अस्ति। आनेतुम् इदानीं समयः भवति,
नैव पूर्वं समयः भवति स्म, आनयनसमये एव पुनः गच्छति स्म, अन्य अन्यविषयेषु वृत्तिः। अतः एतत् सर्वं यदा निरीक्षणं क्रियते तदा अस्माभिः अवगम्यते परिवर्तनम् अस्ति उत नास्ति। यदि नास्ति तर्हि वयं केवलं शृणुमः, आचरणे न स्थापयामः। यदि आचरणे स्थापयामः तर्हि भविष्यति, आचरणेपि स्थापनीयं भवति। तदर्थं किञ्चित् आग्रहः नियमः आवश्यकः भवति। न भवति चेत् किञ्चित् उपवेशनस्य आरम्भः करणीयः, घण्टाम् अर्धघण्टाम् उपवेष्टुम् अभ्यासः करणीयः। विषय विषय बाह्य विषय चिन्तनस्य अपेक्षया वेदांत विषय चिन्तनं करणीयम्, आत्मस्वरूप चिन्तनं करणीयम्, ईश्वर चिन्तनं करणीयं, ध्यानं करणीयं। किञ्चित् ईश्वरस्य ध्यानं करणीयम्, ओंकारस्य ध्यानं वा किमपि आलम्बनं स्वीकृत्य करणीयं भवति। तदा एव धन्यवादः। अन्यत् किमपि तर्हि मिलामः। अस्तु, धन्यवादः।